मित्राणि अष्टमकक्ष्यायाः तृतीयः पाठः डिजिभारतम् अस्माभिः पठितः। इदानीम् अस्य पाठस्य अभ्यासप्रश्नान् पश्यामः। आगच्छन्तु। प्रथमः प्रश्नः। अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखत। एकपदेन एव उत्तराणि लेखनीयानि। पाठः अस्माभिः पठितः। प्रश्नं पठित्वा पाठभागात् उचितम् उत्तरं चित्वा लेखनीयं। पश्यामः। प्रथमः प्रश्नः। कुत्र डिजिटल् इण्डिया इत्यस्य चर्चा भवति? कुत्र डिजिटल् इण्डिया इत्यस्य चर्चा भवति? कुत्र इति प्रश्नवाचकः शब्दः। तदनुसारम् उत्तरम् अस्माभिः द्रष्टव्यं। पश्यामः। सम्पूर्णे विश्वे। सम्पूर्णे विश्वे। ओके। द्वितीयः प्रश्नः। केन सह मानवस्य आवश्यकता परिवर्तते? केन सह मानवस्य आवश्यकता परिवर्तते? अत्र केन इति प्रश्नवाचकः शब्दः। उत्तरं पश्यामः। कालपरिवर्तनेन। कालपरिवर्तनेन। ओके। तृतीयः प्रश्नः। आपणे वस्तूनां क्रयसमये केषाम् अनिवार्यता न भविष्यति? आपणे वस्तूनां क्रयसमये केषाम् अनिवार्यता न भविष्यति? पश्यन्तु, अत्र प्रश्नवाचकः शब्दः अस्ति केषाम्। उत्तरं पश्यामः। रूप्यकाणाम्। रूप्यकाणाम्। ओके। इदानीं चतुर्थः प्रश्नः। कस्मिन् उद्योगे वृक्षाः उपयुज्यन्ते? कस्मिन् उद्योगे वृक्षाः उपयुज्यन्ते? पश्यन्तु, अत्र प्रश्नवाचकः शब्दः अस्ति कस्मिन् अथवा कस्मिन् उद्योगे इति। उत्तरं पश्यामः। कर्गदोद्योगे। कर्गदोद्योगे। ओके। इदानीं पञ्चमं प्रश्नं पश्यामः। अद्य सर्वाणि कार्याणि केन साधितानि भवन्ति? अद्य सर्वाणि कार्याणि केन साधितानि भवन्ति? पश्यन्तु, अत्र प्रश्नवाचकः शब्दः अस्ति केन। ओके। उत्तरं पश्यामः। सङ्गणकनामकेन यन्त्रेण। सङ्गणकनामकेन यन्त्रेण। पश्यन्तु, अत्र पदद्वयमस्ति, तथापि चिन्ता नास्ति। यथा पाठ्यपुस्तके दत्तं तथैव अस्माभिः उत्तरमपि दातव्यम्। अस्तु, इदानीं द्वितीयं प्रश्नं प्रति गच्छामः। द्वितीयं प्रश्नं पश्यामः। द्वितीयः प्रश्नः। अधोलिखितान् प्रश्नान् पूर्णवाक्येन उत्तरत। अत्र पूर्णवाक्येन उत्तरं देयं। प्रथमे प्रश्ने अस्माभिः एकपदेन उत्तरं दत्तम्। इदानीं पाठं पठित्वा पाठात् चित्वा पूर्णवाक्येन प्रश्नानाम् उत्तराणि देयानि। अवगतं खलु? इदानीं प्रश्नान् प्रति गच्छामः। प्रथमः प्रश्नः। प्राचीनकाले विद्या कथं गृह्यते स्म? प्राचीनकाले विद्या कथं गृह्यते स्म? दोस्तों, यहाँ देखो, पूर्णवाक्येन उत्तरता टाइप क्वेश्चन का
जवाब लिखने का एक आसान रास्ता है। पहले हमें क्वेश्चन में जो प्रश्नवाचक शब्द है उसको आइडेंटिफाई करना है। उसके बाद उसके अनुसार लेसन से आंसर का शब्द आइडेंटिफाई करना है। देन उस प्रश्नवाचक शब्द को इस आंसर वर्ड से रिप्लेस करना है। बस फिर जैसे क्वेश्चन वैसे लिखो, आंसर बन जाएगा। इदानीं पश्यामः। उत्तरं प्राचीनकाले विद्या श्रुतिपरम्परया गृह्यते स्म। आंसरिंग वर्ड इज श्रुति परंपरया। कथम प्रश्नवाचक शब्द है, उसको हम रिप्लेस किए, बाकी सब जैसे क्वेश्चन में है वैसे लिखे हैं। देखो, प्राचीन काले विद्या श्रुति परंपरया गृह्यते स्म। ओके, इदानीं द्वितीयं प्रश्नं प्रति गच्छामः। वृक्षाणां कर्तनं कथं न्यूनतां यास्यति। वृक्षाणां कर्तनं कथं न्यूनतां यास्यति। उत्तरं पश्यामः। सङ्गणकस्य अधिकाधिकप्रयोगेण इति उत्तरमस्ति। पूर्णवाक्येन कथं लेखनीयं? वृक्षाणां कर्तनं सङ्गणकस्य अधिकाधिकप्रयोगेण न्यूनतां यास्यति। ओके, इदानीं तृतीयं प्रश्नं प्रति गच्छामः। पश्यन्तु। चिकित्सालये कस्य आवश्यकता अद्य नानुभूयते। चिकित्सालये कस्य आवश्यकता अद्य नानुभूयते। अत्र प्रश्नवाचकः शब्दः अस्ति कस्य। आगच्छन्तु पश्यामः। उत्तरं रूप्यकाणाम्। उत्तरपदमस्ति रूप्यकाणां। पूर्णवाक्येन कथं लेखनीयं? चिकित्सालये रूप्यकाणाम् आवश्यकता अद्य नानुभूयते। ओके, इदानीं वयम् अग्रे गच्छामः। चतुर्थः प्रश्नः। वयं कस्यां दिशि अग्रे सरामः। वयं कस्यां दिशि अग्रे सरामः। अत्र प्रश्नवाचकः शब्दः अस्ति कस्याम् इति। आगच्छन्तु उत्तरं पश्यामः। डिजि भारतम् इति अस्यां दिशि इति अस्ति पाठ्यपुस्तके। सो उत्तरं किं स्यात्? वयं डिजि भारतम् इति अस्यां दिशि अग्रे सरामः। ओके, पञ्चमं प्रश्नं पश्यामः। वस्त्रपुटके केषाम् आवश्यकता न भविष्यति। वस्त्रपुटके केषाम् आवश्यकता न भविष्यति। अत्र प्रश्नवाचकः शब्दः अस्ति केषाम्। आगच्छन्तु उत्तरं पश्यामः। रूप्यकाणाम् इति उत्तरं पदम् अस्ति। पूर्णवाक्येन कथं लेखनीयं? वस्त्रपुटके रूप्यकाणाम् आवश्यकता न भविष्यति। ओके, इदानीम् अग्रे गच्छामः तृतीयं प्रश्नं प्रति। आगच्छन्तु तृतीयं प्रश्नं पश्यामः। तृतीयः प्रश्नः। रेखाङ्कितपदानि अधिकृत्य प्रश्ननिर्माणं कुरुत। यत् पदम् अत्र रेखाङ्कितम् अस्ति तस्य पदस्य आधारेण प्रश्ननिर्माणं करणीयं। कथं प्रश्ननिर्माणं करणीयं? पश्यामः। यत् पदं रेखाङ्कितम् अस्ति प्रथमं वयं तस्य लिङ्गं, विभक्तिं, वचनं च पश्यामः। तदनन्तरं तस्मिन् लिङ्गे, तस्मिन् वचने, तस्यां विभक्तौ किं शब्दस्य रूपं लिखामः।
ओके, जो लिंग विभक्ति वचन है रेखांकित शब्द का, उसी लिंग उसी विभक्ति उसी वचन में किम शब्द का रूप लेकर इस रेखांकित शब्द को रिप्लेस करने से क्वेश्चन बन जाता है। मोस्टली 95% स्थानों में। रिमेनिंग 5% प्रश्नवाचक शब्द होते हैं, कुत्र, कथम, कीदृशम इत्यादि। सो नॉर्मली जैसे हम अभी बोले हैं, किम शब्द के प्रयोग से हम प्रश्नवाचक शब्द बना सकते हैं। ओके, आगच्छन्तु पश्यामः। प्रथमं वाक्यं, भोजपत्रोपरि लेखनम् आरब्धम्। लेखनम् इति पदं रेखाङ्कितम् अस्ति। लेखनमिति नपुंसकलिङ्गे अस्ति, प्रथमा विभक्तौ अस्ति, एकवचनम् अस्ति। किं शब्दस्य नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचनं रूपं किम् अस्ति? किम्। अतः प्रश्नः भवति भोजपत्रोपरि किम् आरब्धम्। ओके, द्वितीयं वाक्यं पश्यामः। लेखनार्थं कर्गदस्य आवश्यकतायाः अनुभूतिः न भविष्यति। अत्र कर्गदस्य इति पदं रेखाङ्कितम् अस्ति। नपुंसकलिङ्गः, षष्ठी विभक्तिः, एकवचनं। किं शब्दस्य नपुंसकलिङ्गे षष्ठी विभक्तौ एकवचनं रूपं किमस्ति? कस्य। अतः प्रश्नः भवति लेखनार्थं कस्य आवश्यकतायाः अनुभूतिः न भविष्यति। ओके, तृतीयं वाक्यं पश्यामः। विश्रामगृहेषु कक्षं सुनिश्चितं भवेत्। ओके, विश्रामगृहेषु इति रेखाङ्कितं पदम् अस्ति। किं लिङ्गमस्ति? का विभक्तिः अस्ति? किं वचनमस्ति? विश्रामगृहेषु नपुंसकलिङ्गः, सप्तमी विभक्तिः, बहुवचनम्। अतः किं शब्दस्य नपुंसकलिङ्गे सप्तमी विभक्तौ बहुवचने रूपम् अस्ति केषु। अतः प्रश्नः भवति केषु कक्षं सुनिश्चितं भवेत्। अत्र यदा सप्तमी विभक्तिः आगच्छति प्रश्ननिर्माणार्थं, तदानीं प्रायः सर्वत्र इति न वदामि, प्रायः सर्वत्र वयं कुत्र इति शब्दस्य प्रयोगं कर्तुं शक्नुमः। एकवचने वा भवतु, द्विवचने वा भवतु, बहुवचने वा भवतु, सरलरूपेण वयं कुत्र इति शब्दस्य प्रयोगेण प्रश्ननिर्माणं कर्तुं शक्नुमः 95% स्थानों में। ओके, अतः कुत्र कक्षं सुनिश्चितं भवेत् इत्यपि उचितम् उत्तरं स्यात्। अग्रे गच्छामः। चतुर्थं वाक्यं, सर्वाणि पत्राणि चलदूरभाषयन्त्रे सुरक्षितानि भवन्ति। चलदूरभाषयन्त्रे इति रेखाङ्कितं पदम् अस्ति। पश्यामः। नपुंसकलिङ्गः, सप्तमी विभक्तिः, एकवचनं। नपुंसकलिङ्गे सप्तमी विभक्तौ एकवचने किं शब्दस्य रूपमस्ति? कस्मिन्। अतः प्रश्नः भवति सर्वाणि पत्राणि कस्मिन् सुरक्षितानि भवन्ति। ओके मित्राणि, अत्रापि कुत्र शब्दस्य प्रयोगः कर्तुं शक्यते। अहं प्रथममेव उक्तवान्, यत्र सप्तमी विभक्तिः आगच्छति तत्र कुत्र शब्दस्य प्रयोगं कृत्वा अपि वयं प्रश्ननिर्माणं कर्तुं शक्नुमः इति। अतः सर्वाणि पत्राणि कुत्र सुरक्षितानि भवन्ति इत्यपि साधु एव। ओके, इदानीं
पञ्चमं वाक्यं पश्यामः। वयम् उपचारार्थं चिकित्सालयं गच्छामः। अत्र उपचारार्थम् इति पदं रेखाङ्कितम् अस्ति। अत्र अस्माकं प्रथमोपायः न चलति। विभक्तिवचनलिङ्गानुसारं प्रश्ननिर्माणं न सम्भवति, यतोहि उपचारार्थम् इति अव्ययपदम् अस्ति। अतः प्रश्नवाचकशब्देन एव प्रश्ननिर्माणं करणीयं। पश्यामः। उपचारार्थं किमर्थम्? अतः प्रश्नः भवति वयं किमर्थं चिकित्सालयं गच्छामः? ओके, अवगतं खलु? इदानीं वयम् अग्रे गच्छामः। चतुर्थः प्रश्नः। उदाहरणम् अनुसृत्य विशेषणविशेष्यमेलनं कुरुताम्। उदाहरणानि दत्तानि सन्ति, तानि दृष्ट्वा उचितयोः विशेषणविशेष्ययोः मेलनं करणीयं। मित्राणि, अत्र पाठ्यपुस्तके काश्चन त्रुटयः आसन्। अत्र ताः त्रुटयः मया शुद्धीकृताः। एकवारं तानि अहं सूचयामि। मनोगतानि इति आवश्यकमासीत्। पाठ्यपुस्तके मनोगताः इत्येव अस्ति। तथा सामग्री इति ऑप्शन् आवश्यकमासीत्। तदपि पाठ्यपुस्तके न दत्तं। मया तदपि अत्र शुद्धीकृतम् अस्ति। ओके, इदानीं पश्यामः प्रश्नान्। मित्राणि, ततः पूर्वं विशेषणविशेष्ययोः प्रयोगम् अधिकृत्य किञ्चित् वदामि। संस्कृतभाषायाम् अयं नियमः अस्ति यत् यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः स्युः विशेषणस्य अपि। अर्थात् यस्यां विभक्तौ यस्मिन् लिङ्गे यस्मिन् वचने च अस्ति विशेष्यपदं तस्यां विभक्तौ तस्मिन् लिङ्गे तस्मिन् वचने एव स्यात् विशेषणपदम् अपि। ओके, जिस विभक्ति में, जिस वचन में, जिस लिंग में विशेष्यम शब्द है, उसी लिंग, उसी विभक्ति, उसी वचन में होना चाहिए विशेषण शब्द भी। ओके, पश्यामः। संपूर्णे, मौखिकं, मनोगतानि, टङ्किता, महान्, मुद्राविहीनः। विशेष्यपदानि भारते सामग्री, उपकारः, ज्ञानं, विनिमयः, कार्याणि। इदानीं मेलनं कुर्मः। एकम् अत्र दत्तम् अस्ति, सम्पूर्णे भारते। ओके, मौखिकं ज्ञानं, मौखिकं ज्ञानं, मनोगतानि कार्याणि, मनोगतानि कार्याणि, टङ्किता सामग्री, टङ्किता सामग्री, महान् उपकारः, महान् उपकारः, मुद्राविहीनः विनिमयः, मुद्राविहीनः विनिमयः। ओके, एकवारमपि वदामि। मौखिकं ज्ञानं, मनोगतानि कार्याणि, टङ्किता सामग्री, महान् उपकारः, मुद्राविहीनः विनिमयः। ओके, अवगतं खलु? इदानीम् अग्रे गच्छामः पञ्चमं प्रश्नं प्रति। आगच्छन्तु। पञ्चमः प्रश्नः। अधोलिखितपदयोः संधिं कृत्वा लिखत। नीचे दिए हुए पदों का, दो पदों का संधि करके लिखो। तयोः पदयोः मेलनं
करणीयं सन्धिं कृत्वा इत्यर्थः। पश्यामः। पदस्य अधिगम अस्य क्या होगा? पदस्यास्य। अकारः अधिगम अकारः आकारः दीर्घसन्धिः अस्ति। पदस्यास्य। ओके। द्वितीयं पश्यामः। तालपत्र अधिगम उपरि। तालपत्रोपरि। अकारः अधिगम उकारः ओकारः भवति। अत्र गुणसन्धिः अस्ति। तालपत्रोपरि। तृतीयं पश्यामः। च अधिगम अतिष्ठत। चातिष्ठत। अकारः अधिगम अकारः आकारः भवति। दीर्घसन्धिः। चातिष्ठत। चतुर्थं पश्यामः। कर्गद अधिगम उद्योगे। कर्गदोद्योगे। अकारः अधिगम उकारः ओकारः भवति। गुणसन्धिः। कर्गदोद्योगे। ओके। इदानीं पञ्चमं पश्यामः। क्रय अधिगम अर्थम। क्रयार्थम। अकारः अधिगम अकारः आकारः भवति। दीर्घसन्धिः। क्रयार्थम। ओके। एकवारमपि पुनः पश्यामः। पदस्य अधिगम अस्य पदस्यास्य। तालपत्र अधिगम उपरि तालपत्रोपरि। च अधिगम अतिष्ठत चातिष्ठत। कर्गद अधिगम उद्योगे कर्गदोद्योगे। क्रय अधिगम अर्थम क्रयार्थम। ओके। इदानीम् अग्रे गच्छामः षष्ठं प्रश्नं प्रति। षष्ठः प्रश्नः। उदाहरणम् अनुसृत्य अधोलिखितेन पदेन लघुवाक्यनिर्माणं कुरुत। पदानि दत्तानि सन्ति। तेषां पदानां प्रयोगं कृत्वा नूतनानि लघुलघुवाक्यानि अस्माभिः निर्मातव्यानि। एकम् उदाहरणम् अत्र दत्तम् अस्ति। पश्यामः। यथा इत्युक्ते जैसे जिज्ञासा। इस शब्द से हमें नया सेंटेंस बनाना है। मम मनसि वैज्ञानिकानां विषये जिज्ञासा अस्ति। जिज्ञासा मतलब क्यूरियोसिटी, जानने की इच्छा। मम मनसि मेरे मन में वैज्ञानिकानां विषये वैज्ञानिकों के बारे में जिज्ञासा अस्ति जानने की इच्छा है। ओके। इदानीं प्रथमं पदम् अस्माकं कृते आवश्यकता मतलब नेसेसिटी जरूरत। ओके। वाक्यनिर्माणं कुर्मः। उत्तमव्यवहाराय संस्कृतपठनस्य आवश्यकता अस्ति। उत्तमव्यवहाराय संस्कृतपठनस्य आवश्यकता अस्ति। उत्तम व्यवहार सीखने के लिए संस्कृत पढ़ने की ज़रूरत है। ओके। द्वितीयं पदं सामग्री। सामग्री मतलब उपकरण साधन। ओके। वाक्यं पश्यामः। यानं गमनागमनस्य सामग्री अस्ति। यानं गमनागमनस्य सामग्री अस्ति मतलब गाड़ी आने जाने की साधन है। ओके। अग्रे गच्छामः।
पर्यावरण सुरक्षा, पर्यावरण सुरक्षा मतलब पर्यावरण की सुरक्षा। ओके, वाक्य निर्माणं कुर्मः। पर्यावरण सुरक्षा सर्वेषां दायित्वम् अस्ति। पर्यावरण सुरक्षा सर्वेषां दायित्वम् अस्ति। पर्यावरण की सुरक्षा करना सबका दायित्व है। ओके, गच्छामः अग्रे। विश्रामगृहं, विश्रामगृहम् अर्थः रेस्ट हाउस। मम विद्यालयस्य समीपे विश्रामगृहम् अस्ति। मम विद्यालयस्य समीपे विश्रामगृहम् अस्ति। मेरे स्कूल के पास एक रेस्ट हाउस है। ओके, इदानीम् अग्रे गच्छामः। सप्तमं प्रश्नं प्रति आगच्छन्तु। सप्तमः प्रश्नः। उदाहरणानुसारं कोष्ठकप्रदत्तेषु शब्देषु चतुर्थी विभक्तिं प्रयुज्य रिक्तस्थानपूर्तिं कुरुत। वाक्यं दत्तमस्ति, रिक्तस्थानम् अस्ति, कोष्ठके एकं पदम् अपि दत्तम् अस्ति। तस्य पदस्य चतुर्थी विभक्तौ रूपं लिखित्वा वाक्यस्य पूर्तिः करणीया। एकम् उदाहरणं दत्तं, पश्यन्तु। डैश् धनं ददातु। कोष्ठके भिक्षुक, भिक्षुकशब्दस्य चतुर्थी विभक्तिरूपम् अस्माभिः लेखनीयं वाक्यपूरणाय। भिक्षुकाय इति चतुर्थी एकवचनं। भिक्षुकाय धनं ददातु। अत्र नियमः अस्ति। दा धातोः प्रयोगे यदा वयं ददामि, ददाति, दा धातोः प्रयोगं कुर्मः तदानीं कर्मवाचकपदं चतुर्थी विभक्तौ एव स्यात् इति नियमः। उपपदविभक्तिः इति कथ्यते। ओके, इसलिए ददातु इति दा धातु का प्रयोग किया है, इसलिए चतुर्थी विभक्ति का ही यूज़ करना चाहिए। ओके, अग्रे गच्छामः। डैश पुस्तकं देहि। डैश पुस्तक दे दो। कोष्ठके दत्तं पदमस्ति छात्र। छात्रशब्दस्य चतुर्थी विभक्तिः अस्ति छात्राय अथवा छात्रेभ्यः बहुवचनं। छात्राय पुस्तकं देहि अथवा छात्रेभ्यः पुस्तकं देहि। ओके, द्वितीयं वाक्यम्। अहं डैश वस्त्राणि ददामि। मैं डैश कपड़ा देता हूँ। कोष्ठके दत्तं पदम् अस्ति निर्धन। निर्धनशब्दस्य चतुर्थी अस्ति निर्धनाय, निर्धनाभ्यां, निर्धनेभ्यः। अतः उत्तरं भवति निर्धनाय अथवा निर्धनेभ्यः। अहं निर्धनाय वस्त्राणि ददामि। अहं निर्धनेभ्यः वस्त्राणि ददामि। उभयमपि साधु। तृतीयं वाक्यं। डैश पठनं रोचते। डैश पढ़ना अच्छा लगता है। अत्र कोष्ठके दत्तं पदम् अस्ति लता। स्त्रीलिङ्गे अस्ति। तस्य चतुर्थी विभक्तौ रूपम् अस्ति लतायै इति। उत्तरं भवति लतायै पठनं रोचते। मित्राणि, अत्रापि ध्यातव्यः अंशः अस्ति यत् रुच् इति धातोः प्रयोगे अपि चतुर्थी विभक्तिः प्रयोक्तव्या। रोचते इति प्रयोगे चतुर्थी विभक्तिः स्यात्। कर्तृपदं चतुर्थी विभक्तौ भवेत् इति उपपदविभक्तिनियमः। अग्रे गच्छामः।
रमेशः डैश अलम, रमेश डैश काफ़ी है। कोष्ठके पदम् अस्ति सुरेश, चतुर्थी विभक्तौ रूपम् अस्ति सुरेशाय, एकवचनमेव सङ्गच्छति अत्रापि। अतः उत्तरं भवति रमेशः सुरेशाय अलम्। मित्राणि, अस्माभिः पठितम् अलम् इति शब्दस्य अर्थद्वयम् अस्ति। एकं स्टॉप डोंट डू, द्वितीयम् अस्ति पर्याप्तं काफ़ी है इनफ। अत्र इनफ काफ़ी है इस अर्थ में प्रयोग किया है। जब हम अलम शब्द पर्याप्त या काफ़ी है या इनफ इस अर्थ में प्रयोग करते हैं तब चतुर्थी विभक्ति का प्रयोग करना चाहिए। ओके, स्टॉप इट या डोंट डू इस अर्थ में जब अलम शब्द का प्रयोग करते हैं तब हमें तृतीया विभक्ति का प्रयोग करना चाहिए। ओके, पश्यामः रमेशः सुरेशाय अलम्। ओके, अग्रे गच्छामः। डैश नमः, कोष्ठके पदम् अस्ति अध्यापक। अध्यापकशब्दस्य चतुर्थी विभक्तौ रूपं किम् अस्ति? अध्यापकाय, अध्यापकाभ्याम्, अध्यापकेभ्यः। अतः उत्तरं भवति अध्यापकाय नमः अथवा अध्यापकेभ्यः नमः। एकवचने वा बहुवचने वा उत्तरं सङ्गच्छति। ओके, अत्रापि ध्यातव्यः अंशः अस्ति यत् नमः शब्दस्य प्रयोगे चतुर्थी विभक्तिः निश्चयरूपेण प्रयोक्तव्या। यदा वयं नमः इति शब्दस्य प्रयोगं कुर्मः तदानीं चतुर्थी विभक्तेः प्रयोगः अनिवार्यः इति अर्थः। अस्तु, अवगतं खलु? अहं चिन्तयामि सर्वेपि प्रश्नाः अस्माभिः चर्चिताः, सम्यक् अवबुद्धाः च। धन्यवादः। पुनः मिलामः। बाय बाय।